सुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम् पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडभद्रमुग्रतुण्डं महाबलम् सर्वनागप्रशमनं विश्वभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वलरोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघानशरणं तत्स्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम् मुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् त्रेतासनोपविष्टं तं सर्वाभरणभूषितम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम् पञ्चास्यं च्युतमनेकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटैरूपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धरम् ॐ हरिमर्कटमर्कटमन्त्रमिदम् परिलिप्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलम् यदि मिञ्चति मुञ्चति वामलता ॐ हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय गिरिवराहाय सकलसम्पत्कराय स्वाहा श्रीपञ्चमुख हनुमन्मन्त्रस्य श्रीरामचन्द्र ऋषि अनुष्टुप् छन्दः पञ्चमुखवीर हनुमान् देवता हनुमानिति बीजम् वायुपुत्र इति शक्तिः अञ्जनीसुत इति कीलकम्
श्रीरामदूत हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिकं विन्यसेत्। ॐ अञ्जनीसुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्ते पर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ पञ्चमुख हनुमते करतलकर पृष्ठाभ्यां नमः। इति करन्यासः। ॐ अञ्जनीसुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वशत। ॐ अग्निगर्भाय कवचाय ॐ रामदूताय नित्यदयाय शक्ति। ॐ पञ्चमुखहरणदे अस्त्राय तत्। विकृतनन्थः